अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ प्रमुखाः वार्ताः। अनुक्रमं तृतीयं वारं नरेन्द्रमोदी प्रधानमन्त्रिपदाय शपथं गृह्णीयात्। रविवासरे अर्थात् जून मासस्य 9 दिनाङ्के सायं सपाद 7 राष्ट्रपतिभवने आयोजयिष्यते शपथग्रहणसमारोहः। अत्रान्तरे स्वीये तृतीये कार्यकाले अपि तेन देशविकासयात्रायाः द्रुतगत्या समेधनपरः विश्वासः प्रदर्शितः। शपथ ग्रहण समारोहात् प्राक् राजनीतिक गतिविधिः तीव्रा। भाजपेति दलेन समम् एनडीए इति दलनेतॄणां मध्ये अद्य आयोजयेत् मन्त्रणाक्रमः। निर्वाचन परिणामम् अवलम्ब्य कांग्रेस कार्यकारी समितेः भविष्यति विचारः। कोलकाता नगरे ममता अपि नवनिर्वाचित सांसदैः समं कुर्यात् मन्त्रणाम्। छत्तीसगढ़ राज्ये नक्सलवादिनः विरोधे सुरक्षाबलैः प्राप्ता महती पुनरपि एका महती सफलता। नारायणपुर दन्तेवाड़ा स्थलसीमावर्तिषु क्षेत्रेषु संघर्षः। व्यापादिताः 7 नक्सलवादिनः। अत्रान्तरे अनेके नक्सलवादिनः व्रणिताः सूच्यन्ते। प्रभूतमात्रायां शस्त्रास्त्राणि विस्फोटकादीनि च प्राप्तानि। केन्द्रीयान्वेषणाभिकरणेन पूर्व रेलमन्त्रिणं लालू प्रसाद यादवं समेत्य 870 आरोपिणः विरोधे शुक्रवासरे स्वीयान्तिमम् आरोपपत्रं पञ्जीकारितम्। विशेषन्यायालयेन जुलाई मासस्य 6 दिनाङ्के निर्णायकप्रतिवेदने कुर्यात् विचारम्। आजीविका प्रदानस्थाने भूमिवञ्चना प्रकरणेन सम्बद्धमस्ति एतत् प्रकरणम्। उत्तर मध्य भारतस्य अधिकांश भागेषु निदाघलहरी। ऋतुविज्ञान विभागानुसारं दक्षिण पश्चिम प्रावृषः अद्य महाराष्ट्रे प्रवेश संभावना। भारतीय टेनिस क्रीडकः सुमित नागलः एटीपी 100 चैलेंजर टूर्नामेंट इत्येतस्याः स्पर्धायाः निर्णायकचक्रे स्थानम् अवाप्तुं खेलिष्यति। उपान्त्यचक्रे फ्रांस देशस्य लुका वैन इत्यनेन समं भविष्यति तदीय क्रीडा। 20-20 क्रिकेट विश्व चषके अफगानिस्तान दलं विरुध्य न्यूजीलैंड दलेन समं स्पर्धा। तावत् द्वितीये स्पर्धाक्रमे बांग्लादेशेन पणकं विजित्य कन्दुकक्षेपः चितः। अद्य अन्यासु स्पर्धासु नीदरलैंड्स, दक्षिणाफ्रीका, ऑस्ट्रेलिया, इंग्लैंड दलानां मध्ये भवेयुः स्पर्धाः। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः आधिकारिके सामाजिक सञ्जालपटले एक्स इत्यत्र प्रधानमन्त्री नरेन्द्रमोदी तृतीयवारं देशस्य प्रधानमन्त्रित्वेन नियुक्तः भवेत् इत्याख्यं छायाचित्रं प्रकाशितं गतम्। अत्रावसरे राष्ट्रपतिवर्या प्रधानमन्त्रिणं दधि शर्करां खादयित्वा नवकार्यकालम् आलक्ष्य तस्मै शुभकामनाः प्रदत्तवती। नरेन्द्र मोदी पुनः एकवारं श्वः अर्थात् रविवासरे सायं तृतीयवारं प्रधानमन्त्रित्वेन शपथवचनं स्वीकरिष्यति। शुक्रवासरे सायं राष्ट्रपतिना समं सम्मेलनानन्तरं नरेन्द्र मोदी राष्ट्रपतिभवनात् बहिः पत्रकारान् सम्बोधितवान्। अत्रान्तरे सः अनुक्रमं तृतीयधा एनडीए इति दलाय जनादेशप्रदानम् आलक्ष्य देशवासिनः प्रति आभारं प्रकटितवान्। जिस गति से देश आगे बढ़ा है, समाज के हर क्षेत्र में परिवर्तन साफ साफ नजर आ रहा है। 25 करोड़ लोगों का गरीबी से बाहर आना, ये अपने आप में हर भारतीय के लिए बड़ा गर्व का विषय है। और मैं देशवासियों को विश्वास दिलाता हूं कि 18वीं लोकसभा में भी, हमारे 5 साल के कार्यकाल में भी, हम उसी गति के साथ, उतने ही समर्पण भाव से देश की आशा आकांक्षाओं को पूर्ण करने में कोई कमी नहीं रखेंगे।
सममेव अनुक्रमं तृतीयवारं प्रधानमन्त्रिपदाय शपथं स्वीकुर्वन् नरेन्द्रमोदी देशवासिनः सविश्वासम् उक्तवान् यत् तदीये तृतीये कार्यकाले अपि देशस्य विकासयात्रा द्रुतगत्या अग्रे सरिष्यति। एनडीए संयुतिपक्षतः संसदीय दलस्य नेतृत्वेन चयनानन्तरं प्रधानमन्त्रिणा नवनिर्वाचितसांसदाः सम्बोधिताः। प्रधानमन्त्रिणा भाजपा एनडीए इत्यनयोः मध्ये दृढविश्वासस्य सेतोः चर्चा कृता। प्रधानमन्त्रिणा उक्तं यत् समग्रं विश्वं निर्वाचनपरिणामं एनडीए संयुतेः महाविजयं मन्यते। अंतर्राष्ट्रीय दृष्टि से भारत ने अपने आप को स्थापित किया आदरणीय प्रधानमंत्री मोदी जी के नेतृत्व में। वहीं देश का इंफ्रास्ट्रक्चर आगे बढ़ा और वहीं गांव मजबूत हुआ, गरीब को ताकत मिली, महिलाओं का सशक्तिकरण हुआ, युवाओं के आकांक्षाओं को पंख लगे, हमारे किसानों को मुख्य धारा में लाया गया और हमारे दलितों को सम्मान के साथ आगे बढ़ने का रास्ता रखा। लोकसभा निर्वाचनस्य परिणामानन्तरं कांग्रेस दलेन कार्यसमितेः उपवेशनम् आकारितम्। अद्य प्रातः 11 वादने कांग्रेस दलस्य मुख्यालये मल्लिकार्जुन खड़गेः इत्येतस्य नेतृत्वे एतदुपवेशनं भविष्यति। सूच्यते यत् अद्यतने उपवेशने निर्वाचनपरिणामानां विषये चर्चा भविष्यति इति। एतस्मिन् निर्वाचने कांग्रेस दलेन 99 आसनानि प्राप्तानि। एष परिणामः गतलोकसभानिर्वाचनस्य परिणामात् श्रेष्ठः अस्ति इत्यपि अवधेयम्। केन्द्रीयान्वेषणाभिकरणेन पूर्व रेलमन्त्रिणं लालू प्रसाद यादवं समेत्य 78 आरोपिणः विरोधे शुक्रवासरे स्वीयान्तिमम् आरोपपत्रं पञ्जीकारितम्। एतत् प्रकरणम् अवलम्ब्य विशेषन्यायालयः जुलाई मासस्य 6 दिनाङ्के निर्णायकप्रतिवेदने विचारं कुर्यात्। ध्येयं यत् आजीविकाप्रदानस्थाने भूमिवञ्चना सम्बद्धे एतस्मिन् प्रकरणे 38 अभ्यर्थिनः अथ प्राशासनिकाधिकारिणः अपि सम्मिलिताः सन्ति। छत्तीसगढ़स्य बस्तर इत्यत्र नक्सलवादिभिः समम् आरक्षिदलानां संघर्षः अभवत्। एषः संघर्षः दन्तेवाड़ा नारायणपुर बस्तर जनपदानां सीम्नि अभवत्। आदिनं गोलीकाण्डे सैनिकाः 7 नक्सलजनान् मारितवन्तः, यस्मिन् एकः क्षेत्रप्रमुखः अपि अस्ति। एतस्य कृते 8 लक्षरूप्यकाणां पुरस्कारः घोषितः आसीत्। अस्मिन् कार्याचरणे 3 सैनिकाः अपि व्रणिताः जाताः। एतस्मिन् संघर्षे बहवः नक्सलजनाः अपि व्रणिताः सन्ति, येन मृतकानां संख्या वर्धितुं शक्नोति इति सम्भाव्यते। आपदलस्य सांसदा स्वाति मालीवालः इत्यनया सह आक्रमणप्रकरणे कारागृहे निगडितस्य दिल्ल्यां मुख्यमन्त्रिणः अरविन्द केजरीवालस्य मुख्यपरामर्शकस्य विभवकुमारस्य मुक्तियाचिका न्यायालयेन निरस्ता। तावत् स्वाति मालीवालेन सह दुर्व्यवहारस्य आरोपः विभवकुमारे अस्ति। न्यायालयस्य एतस्य निर्णयानन्तरं विभवकुमारः कारागृहे एव स्थास्यति। सूचना प्रसारण मंत्रालयस्य सचिवः संजय जाजुः, आयुष मंत्रालयस्य सचिवः वैद्यः राजेश कोटेचाः च अन्ताराष्ट्रिय योग दिवसाय समीक्षोपवेशनं कृतवन्तौ। अस्य उपवेशनस्य मुख्योद्देश्यं जून मासस्य 21 दिनाङ्के योग दिवसम् आचरितुं संचार प्रसार गतिविधीनां समीक्षोपवेशनम् आसीत्। योगं प्रति जागरूकतायाः विषये विविधाः कार्यक्रमाः राष्ट्रिय प्रसारक दूरदर्शन माध्यमेन अथ आकाशवाणी माध्यमेन प्रसारिताः भविष्यन्ति। दूरदर्शने विशेष कार्यक्रमाः योगविशेषज्ञैः सह साक्षात्काराः च प्रसारयिष्यन्ते। सहैव आयुष मन्त्रालयान्तर्गतं मोरार्जी देसाई राष्ट्रिय योग संस्थानम् आकाशवाणी च संयुक्तरूपेण योगस्य जीवनशैलीरूपेण प्रचारार्थं कार्यक्रमान् प्रसारयिष्यति।
प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य प्रसारणम् अद्य शनिवासरे सायं 6:30 भविष्यति। एतस्य एव कार्यक्रमस्य पुनः प्रसारणं रविवासरे प्रातः 7:30 भवन्तः द्रष्टुं शक्ष्यन्ते। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। वृक्षाः सत्पुरुषाः